माणिक्यवीणामुपलालयन्तीं मदालसां मञ्जुळवाग्विलासां माहेन्द्रनीलद्युतिकोमलाङ्गीं मातङ्गकन्यां मनसा स्मरामि। चतुर्भुजे चन्द्रकलावतंसे कुचोन्नते कुङ्कुमरागशोणे पुण्ड्रेक्षुपाशाङ्कुशपुष्पबाण हस्ते नमस्ते जगदेकमातः। माता मरकतश्यामा मातङ्गी मदशालिनी कुर्यता कटाक्षं कल्याणि कदम्बवनवासिनी। जय मातङ्गतनये जय नीलोत्पलद्युते जय सङ्केतरसिके जय लीलाशुकप्रिये। जय जननि सुधा समुद्रान्तहृद्यन्मणिद्वीपसम्रूढबिल्वाडवी मध्यकल्पद्रुमाकल्पकादम्बकान्तारवासप्रिये कृत्तिवासप्रिये सर्वलोकप्रिये सादरारब्धसङ्गीतसम्भावना सम्भ्रमालोलनीपस्रगाबद्धचोनीसनातत्रिके सानुमत्पुत्रिके शेखरीभूतशीतांशुरेखामयूहावली बद्धसुस्निग्धनीलालकश्रेणिशृङ्गारिते लोकसम्भाविते कामलीलाधनुस्सन्निभभ्रूलता पुष्पसन्दोहसन्देहकृल्लोचने वाक्सुधासेचने चारुगोरोचना पङ्गकेलीललामाभिरामे सुरामे रमे प्रोल्लसज्वालिका मौक्तिकश्रेणिका चन्द्रिका मण्डलोद्भासि लावण्य गण्डस्थलन्यस्तकस्तूरिका पत्ररेखा समुद्भूत सौरभ्य सम्भ्रान्त भृङ्गाङ्गणा गीत सन्ध्रीभवन्मन्त्रतन्त्रीश्वरे सुस्वरे भास्वरे वल्लकी वादना प्रक्रियालोलता लीतलाबद्धता टङ्कभूषा विशेषान्विते सिद्धसम्मानिते दिव्यहाला मदोद्वेलहे लालसच्चक्षुरान्दोलन श्रीसमाक्षिप्तकर्णैकनीलोत्पले श्यामले पूरिताशेषलोकाभिवाञ्छाफले श्रीफले श्वेतबिन्दुलसत्त्वाललावण्यनिष्यन्द सन्दोह सन्देह कृन्नासिका मौक्तिके सर्वमन्त्रात्मिके सर्वविश्वात्मिके कालिके मुग्धमण्डस्मितोदार वक्त्रस्फुरत्पूगताम्बूलकर्पूरगण्डोत्करे ज्ञानमुद्राकरे सर्वसम्पत्करे पद्मभास्वत्करे श्रीकरे कुण्डपुष्पद्युति स्निग्धदण्डावळि निर्मलालोलकल्लोलसम्मेलन स्मेरशोणाधरे चारुवीणाधरे पक्वबिम्बाधरे। सुललित नवयौवनारम्भ चन्द्रोदयोद्वेललावण्यदुग्धार्णवाविर्भवत्कम्बुबिम्बोकभृत्कन्धरे सत्कलामन्दिरे मन्तरे दिव्यरत्नप्रभाबन्धुरच्चन्नहारादिभूषा समुद्योतमाना नवद्यांशु शोभे शुभे रत्नकेयूररश्मिच्छटां पल्लव प्रोल्लसत्तोर्लता राजिते योगिभिः पूजिते विश्वदिन्मण्डलव्यापि माणिक्यतेजस्फुरत्कङ्कणालङ्कृते विभ्रमालङ्कृते साधके सत्कृते वासरारम्भवेलासमजृम्भमानारविन्दप्रतिच्छन्नपाणिद्वये सन्ततोद्यद्वये अत्व। हृदये दिव्यरत्नोर्मिकादि हृदि स्तोमसन्ध्यायमानाङ्गुली पल्लवो ध्यानकेन्दुप्रभा मण्डले सन्नुता खण्डले चित्प्रभा मण्डले प्रोल्लसत्कुण्डले तारकाराजिनी काशहारावली स्मेरचारुस्तना भोगभारा नमन् मध्यवल्ली वलिच्छेदवीचि समुल्लास सन्दर्शिताकार सौन्दर्य रत्नाकरे वल्लके भृत्करे किङ्कर श्रीकरे हेमकुम्भोपमोत्तुङ्गवक्षोज भारावनम्रे त्रिलोकावनम्रे लसद्वृत्तगम्भीरनाभिसरितीरशैबालशङ्काकर श्यामरोमावली भूषणे मञ्जु सम्भाषणे चारु सिञ्चत्कटी सूत्रनिर्भर्सितानङ्कलीलाधनुसिञ्चिनीडाम्बरे दिव्यरत्नाम्बरे पद्मरागोल्लसन्मेखला भास्वर श्रोणि शोभाजित स्वर्णभूभृत्तले चन्द्रिका शीतले विकसित नवकिंशुकाताम्रदिव्यांशु कच्चन्न चारु शोभा पराभूत सिन्धूर शोणायमानेन्द्र मादङ्गहस्तार्गले वैभवानर्गले श्यामले कोमल स्निग्ध नीलोत्पलोद्भासितानङ्गचूनीरशङ्काकरोद्धाम जङ्घालते चारुलीलागते नम्रदिक्पालसीमन्तिनी कुन्तल स्निग्ध नीलप्रभा पुञ्ज सञ्जात दुर्वाङ्कुरा शङ्कसारङ्ग संयोग रिङ्घानखेन्दुज्ज्वल प्रोज्ज्वले निर्मले प्रह्वदेवेश लक्ष्मीश भूतेश दैत्येश यक्षेश वागीश कोणेश तोयेश वायुवग्निकोटिरमाणिक्य संकृष्ट बालातबोद्धमालाक्षार सारुण्य तारुण्य लक्ष्मी गृहीताङ्घ्रिपद्मे सुपद्मे भूमे सुरुचिर नवरत्नपीठस्थिते सुस्थिते रत्नसिंहासने रत्नपद्मासने शङ्खपद्मद्वयोपाश्रिते तत्र विघ्नेश दूर्वावतु क्षेत्रपालैर्युते मत्तमातङ्गकन्यासमूहान्विते मञ्जुळा मेनकाद्यङ्गना मानिते भैरवैरष्टभिर्वेष्टिते देवि वामादिभिः संश्रुते शक्तिभिः सेविते धातृलक्ष्म्यादिशक्त्यष्टकै संयुते मातृकामण्डलैर्मण्डिते भैरवी संवृते यक्षगन्धर्वसिद्धाङ्गनामण्डलैरर्चिते पञ्चबाणात्मिके पञ्चबाणेन रत्या च सम्भाविते प्रीतिभाजा वसन्तेन चानन्दिते भक्तिभाजां परं श्रेयसे कल्पसे योगिनां मानसे द्योतसे छन्दसा मोजसा भ्राजसे गीतविद्या विनोदाति तृष्णेन कृष्णेन सम्पूज्यसे भक्तिमच्चेतसा वेधसा स्तूयसे विश्वहृद्येन वाक्येन विद्याधरै गीयसे श्रवणहरण दक्षिणक्वानया वीणया किन्नरैर्गीयसे यक्षगन्धर्वसिद्धाङ्गनामण्डलैरर्च्यसे सर्वसौभाग्यवाञ्छावतीभिः सुराणां समाराध्यसे सर्वविद्याविशेषात्मकं चातुघाता समुच्चाटनं कण्ठमुल्लोल्लसद्वर्णराचित्रये कोमलं श्यामलोदारपक्षद्वयं तुण्डशोभातिदूरीभवत् किं शुकं तं शुकं लालयन्ती परिक्रीडसे पाणिपद्मद्वयेनाक्षमालामपि स्फाटिकीं ज्ञानसारात्मकं पुस्तकं चाङ्कुशं पाशमा बिभ्रती येन सञ्चिन्त्यसे तस्य वक्त्रान्तराघट्य पद्यात्मिका भारती निःसरेत् येन वा यावका भाकृतिर्भाव्यसे तस्य वश्या भवन्ति स्त्रियः पुरुषः येन वा शातकुम्भत्युते। भाव्यसे सोऽपि लक्ष्मी सहस्रै परिक्रीडते किं न सिद्ध्येद्वपुः कोमलं चन्द्रचूडान्वितं तावकं ध्यायत्। तस्य लीलासरोवारिधिः तस्य केलीवनं नन्दनं तस्य भद्रासनं भूतलं तस्य गीर्देवता किङ्करी तस्य चाङ्ग्याकरी श्रीः स्वयम्। सर्वतीर्थात्मिके सर्वमन्त्रात्मिके सर्वतन्त्रात्मिके सर्वयन्त्रात्मिके सर्वपीठात्मिके सर्वतत्त्वात्मिके सर्वशक्त्यात्मिके सर्वविद्यात्मिके सर्वयोगात्मिके सर्वनादात्मिके सर्वशब्दात्मिके सर्वविश्वात्मिके सर्वदीक्षात्मिके सर्वसर्वात्मिके सर्वमुद्रात्मिके सर्वचक्रात्मिके सर्ववर्णात्मिके सर्वरूपे जगन्मातृके पाहि मां पाहि मां पाहि मां देवि तुभ्यं नमो देवि तुभ्यं नमो देवि तुभ्यं नमः।